नमस्कार प्रिय भक्तों, ज्योतिष शास्त्र में शनिदेव को क्रूर ग्रह के रूप में जाना जाता है। वहीं शनिदेव को न्याय प्रधान भी कहा जाता है, क्योंकि शनिदेव भक्तों को उनके कर्मानुसार शुभ अशुभ फल देते हैं। जीवन में सुख, समृद्धि और शांति बनी रहे, इसके लिए शनिवार के दिन शनिदेव की पूजा करनी ज़रूरी है। कहा जाता है कि जिन भक्तों को शनिदेव का आशीर्वाद प्राप्त हो जाता है, वह रंक से भी राजा बन जाता है और उसके जीवन में सारे कष्ट व दुख दूर हो जाते हैं। वो सभी सुखों को प्राप्त करता है। शनिदेव को प्रसन्न रखने के लिए कुछ विशेष मंत्र हैं, जिनमें से एक यह मंत्र भी है, जिसका जप 108 बार शनिवार के दिन करने से कुंडली में शनि ग्रह शांत होते हैं और शनि की 7.5 व ढैया का प्रभाव कम होने लगता है। साथ ही जो भक्त श्रद्धा भाव के साथ इस मंत्र का जप करता है, शनिदेव उन पर अपनी कृपा हमेशा बनाए रखते हैं। तो आइए मित्रों, जानते हैं उस मंत्र के बारे में। लेकिन उससे पहले आपको हमारी वीडियो पसंद आए तो इस वीडियो को दिल से एक लाइक कर कमेंट में जय जय शनिदेव लिखना न भूलें। तो मित्रों, मंत्र कुछ इस प्रकार से है। ओम अपराध सहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं संपत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराध सहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं संपत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराध सहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं संपत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराध सहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं संपत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराध सहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं संपत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराध सहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं संपत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराध सहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं संपत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराध सहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं संपत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराध सहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं संपत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराध सहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं। गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराध सहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराध सहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराध सहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराध सहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराध सहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराध सहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराध सहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराध सहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराध सहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराध सहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराध सहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराध सहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराध सहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति। पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया। दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च। आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च। आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च। आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च। आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च। आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च। आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च। आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च। आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च। आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च। आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च। आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च। आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च। आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च। आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व परमेश्वरं गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखं सम्पत्ति पुण्योऽहं तव दर्शनात्। ॐ अपराधसहस्राणि क्रियन्ते हर्निशं।